श्रीमान् वेंकटनाथार्यः कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तं सदा हृदि ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवं उपास्मये ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवं उपास्महे स्वतः सिद्धं शुद्धस्फटिकमणिभूभृत्प्रतिभटम् सुधा सद्रीचिभिः द्युतिभिरवदात्त्रिभुवनम् अनन्तैस्त्रय्यन्तैः अनुविहितहेशहलहलं हताशेषावद्यं हयवदनमीडिमहिमः समाहारः साम्नां प्रतिपदमृचां धामयजुषां लयः प्रत्यूहानां लहरिविदधिर्बोधजलधेः कथादर्पक्षुभ्यत्कथककुलकोलाहलभवं हरत्वल्तद्वान्तं हयवदनहेश हलहलः प्राची सन्ध्या काचिदन्तर्निशायाः प्रज्ञादृष्टेरञ्जन श्रीरपूर्व वक्त्रीवेदान् भातु मे वाजिवक्र वागीसख्य वासुदेवस्य मूर्तिः विशुद्धविज्ञान घनस्वरूपं विज्ञानविश्राणनबद्धदीक्षं दयानिधौ देहभृतां शरण्यौ देवं हयग्रीवमहं प्रपद्ये अपौरुषेयैरपि वाक्प्रपञ्चैः अद्यापि ते भूतिमदृष्टपारां स्तुवन्नहं मुग्ध इति त्वयैव कारुण्यतो नाथ कटाक्षणीयः दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासन धर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः मन्दो भविष्यन् नियतं विरिञ्चो वाचा निधे वञ्चितभागधेयः दैत्यापनीतान् दययैव भूयोऽपि अध्यापयिष्यो निगमान् न चेत्त्वम् वितर्कडोलां व्यवधूय सत्वेये बृहस्पतिं वर्तयसे यतस्त्वं तेनैव देव त्रिदशेश्वराणाम् अस्पृष्टडोलायितम् आदिराज्यम् अग्नौ समिर्दार्चिषि सप्ततल्तोः आतस्तिवान् मन्त्रमयं शरीरम् अखण्डसारैः अविषाप्रदानैः आप्यायनं व्योमसदां विधत्से यन्मूलमीधृक् प्रतिभाति तत्त्वं या मूलमाम्नाय महाद्रुमाणां तत्त्वेन जानन्ति विशुद्धसत्त्वाः तामक्षरम् अक्षरमातृकायां
त्वाम् अव्याकृतात् व्याकृतवानसि त्वं नामानि रूपाणि च यानि पूर्वं शंसन्ति तेषां चरमां प्रतिष्ठां वागीश्वरत्वं त्वदुपज्ञवाचः मुग्धेन्दु निष्यन्द विलोभनीयां मूर्तिं तवानन्द सुधा प्रसूतिं विपश्चितश्चेतसि भावयन्ते वेलामुदारामिव दुग्धसिल्दो मनोगतं पश्यति यः सदा त्वां मनीषिणां मानसराजहंसं स्वयं पुरो भव विवादभाजः किं कुर्वते तस्य गिरो यतार्हम् अपि क्षणार्धं कलयन्ति ये त्वाम् आप्लावयन्तं विशदैर्मयूखैः वाचां प्रवाहैरनिवारितैस्ते मन्दाकिनी मन्दयितु क्षमल्ते स्वामिन् भवध्यान सुधाभिषेकान् महन्ति धन्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गे शिवानन्दथुम् अङ्कुरन्तम् स्वामिन् प्रति च हृदयेन धन्याः त्वद्यानचन्द्रोदयवर्धमानम् अमान्तमानन्दपयोधिमन्तः पयोभिरक्ष्णां परिवाहयन्ति स्वैरानुभावाः त्वदधीनभावाः समुद्रवीर्याः त्वदनुग्रहेण विपश्चितो नाथ तरन्ति मायां वैहारिकीं मोहन पिञ्चिकान्ते प्राग्निर्मितानां तपसां विपाकाः प्रत्याग्रनिःश्रेयससम्पदो मे समेधि क्षीरं स्तव पादपद्मे सङ्कल्पचिन्तामणय प्रणामाः विलुप्तमूर्धन्यलिपिक्रमाणां सुरेन्द्रचूडापदलालितानां त्वदङ्घ्रिराजीवरजःकणानां भूयान् प्रसादो मयिनाथ भूयात् परिस्फुरन्नूपुरचित्रभानुप्रकाशनिर्धूत तमोनुषङ्गां पदद्वयीं ते परिचिन्महेन्तः प्रबोधराजीव विभात सन्ध्या त्वत्किङ्करालं करणोचितानां त्वयैव कल्पान्तरपालितानां मञ्जुप्रणादं मणिनूपुरं ते मञ्जूषिकां वेदगिरां प्रतीमः सञ्चिन्तयामि प्रतिभादशास्तान् सन्धुक्षयन्तं समयप्रदीपान् विज्ञानकल्पद्रुम पल्लवाभं व्याख्यानमुद्रा मधुरं करौं ते चित्ते करोमि स्फुरिताक्षमालं सव्येतरं नाथ करौ त्वदीयं ज्ञानामृतोदञ्जनलं पठानां लीलाघटी यन्त्रमिव श्रुतानां प्रबोधसिन्धोररुणैः प्रकाशैः प्रवालसङ्गातमिवोद्वहन्तं विभावये देवसपुस्तकं ते वामौ करौ दक्षिणमाश्रितानां
तमांसि भित्वा विशदैर्मयूकैः सम्प्रीणयन्तं विदुषश्च कोरान् निशामये त्वं नवपुण्डरीके शरद्घने चन्द्रमिव स्फुरन्तं दिशन्तु मे देव सदा त्वदीयाः दया तरङ्गानुचरा कटाक्षाः श्रोत्रेषु पुंसाम् अमृतं चरन्तीं सरस्वतीं संश्रित कामधेनुं दिशन्तु मे देव सदा त्वदीयाः दया तरङ्गानुचराः कटाक्षाः श्रोत्रेषु पुंसाम् अमृतं चरन्तीं सरस्वतीं संश्रित कामधेनुं विशेष विपार्षदेषु नाथ विदग्ध गोष्ठी समरांगणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनम् अप्युपेय त्वां चिन्तयन् त्वन्मयतां प्रपन्नः त्वामुद्गृणन् शब्दमयेन धाम्ना स्वामिन् समाजेषु समेधिशीय स्वच्छन्दवदाव बद्धशूरः नानाविधानामगधिकलानां न चापि तीर्थेषु कृतावतारः ध्रुवं तव नाथ परिग्रहाय नवं पात्रम् अहं दयाय नानाविधानामगधिकलानां न चापि तीर्थेषु कृतावतारः ध्रुवं तव नाथ परिग्रहाय नवं पात्रम् अहं दयाय अकम्पनीयन्यपनीति भेदैः अलङ्कृषीरन् हृदयं मदीयं शङ्काकलङ्कापगमोज्ज्वलानि तत्त्वानि संयञ्चि तव प्रसादात् व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्री अमृतविशतैरंशुभिप्लावयन् माम् आविर्भूयात् अनघमहिमा मनसे वागदीश व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशतैरंशुभिप्लावयन् माम् आविर्भूयात् अनघमहिमा मनसे वागधीशः वागर्थसिद्धिहेतोः पठतः यग्रीव संस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचिताहं येतां वागर्थसिद्धिहेतोः पठतः यग्रीव संस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचिताहं येतां कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः सर्वविद्यास्वरूपाय लक्ष्मी संसृष्टवक्षसे मधुपासनलक्ष्याय हयग्रीवाय मङ्गलं हयग्रीवाय मङ्गलम्।